शाय नमः ॐ नमो भगवते विचित्रवीरहनुमन्ते प्रलयकालानलप्रभाज्वलनाय प्रतापवज्रदेहाय अञ्जनीगर्भसम्भुताय प्रकटविक्रमवीरदैत्यदनवक्षरक्षोगणग्रहबन्धनाय भूतग्रहबन्धनाय प्रेतग्रहबन्धनाय पिशाचग्रहबन्धनाय शाकिनिडाकिनिग्रहबन्धनाय ब्रह्मराक्षसग्रहबन्धनाय चोरग्रहबन्धनाय मारीग्रहबन्धनाय एहि एहि अगच्छ अगच्छ आवेशय आवेशय मम हृदये प्रावेशय मम हृदये प्रावेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय व्याघ्रमुखबन्धनाय सर्पमुखबन्धनाय राजमुखबन्धनाय नारीमुखबन्धनाय सभामुखबन्धनाय शत्रुमुखबन्धनाय सर्वमुखबन्धनाय लङ्काप्रासादभञ्जन अमुकं मे वशमानय क्लीं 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 ह्रीं श्रीं श्रीं राजानम् वशमानय श्रीं ह्रीं क्लीं त्रीणाकर्षय क्लीं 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 ह्रीं श्रीं श्रीं राजानं वशमानय श्रीं ह्रीं क्लीं त्रीणाकर्षय शत्रुन्मदर्शय शत्रुन्मदर्शय मारय मारय चूर्णय चूर्णय खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु खे खे श्रीरामचन्द्राज्ञया मम कार्यसिद्धिं कुरु ॐ ह्रां ह्रीं ह्रूं ह्रैं भ्रौं ह्रा फट् स्वाहा विचित्रवीरहनुमून् मम सर्वशत्रून् कुरु ॐ ह्रां ह्रीं ह्रूं ह्रैं भ्रौं ह्रा फट् स्वाहा विचित्रवीरहनुमून् मम सर्वशत्रून् भस्म कुरु हन् हन् हुं फट् स्वाहा एकादशशतवारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति श्रीमारुतिस्तोत्रसम्पूर्णम्